श्री शनैश्चर स्तोत्रम्। ओम अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कौणान्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषो रगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्र पशवो मृगेन्द्र वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशास्य दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारेश नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिक्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवैश्च पठेतु सौख्यं भुवभोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कौणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीराहुस्तोत्रम्। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगे शस्तीक्ष्णद्रष्टः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो निहतः पठेत् जपत्वा तु प्रतिमां रय्यां श्रीसज्जामासुस्थितां नीलैर्गन्धाक्षतैर्पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्या अष्टोत्तरं शतं हुत्वैव भक्तिमान् राहुं प्रार्थयेद्गहनायकम्। सर्वापद्वीनि व्यर्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकरालवदन रविश्चन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा
सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलातिगराल्लास्य गदां नाशयात्खिलान् स्वरभानु सर्ववदन सुधाकर विमर्दन सुरासुरवरस्तुत्यं सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान् जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात्। श्रीकेतुस्तोत्रम् शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशे महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्तधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिः संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीत केतुः शातस्य सौखदः वत्सरं प्रयतां भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरं शतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्काशं काशप्रियं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं शिरोर्धारणवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमां बुधं सौम्यं सोमगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं
तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेषु समाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेदुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रह नक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वा प्रशमं यान्ति व्यासो ब्रूतेन संशयः कोणान्तको रौद्रयमोऽथ वभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुरा किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगास्य पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्र पशवो मृगेन्द्र वन्याश्चये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशास्य दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारेश नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिक्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवैश्च पठेतु सौख्यं भुवभोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातरुत्थाय पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीराहुस्तोत्रम् शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगे सस्तीक्ष्णद्रष्टः क्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो निहतः पठेत् जपत्वा तु प्रतिमां रय्यां श्रीसज्जामासुस्थितां नीलैर्गन्धाक्षतैर्पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्या अष्टोत्तरं शतं हुत्वैव भक्त्यमान् राहुं
प्रार्थयिद्ग्रहनायकम् सर्वपद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकरालवदन रविश्चन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलातिगराल्लास्य गदाम्ने नाशयात्खिलान् स्वरभानु सर्ववदन सुधाकर विमर्दन सुरासुरवरस्तुत्यं सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान् जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात् श्रीकेतुस्तोत्रम् शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशे महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्तधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिः संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीत केतुः शातस्य सौखदः वत्सरं प्रयतां भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरं शतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत् श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्काशं काशपेयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं शिरोर्धारणवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमां बुधं सौम्यं सोमगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं
छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेषु समाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेदुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वा प्रशमं यान्ति व्यासो ब्रूतेन संशयः कोणान्तको रौद्रयमूथ वभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुरा किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगास्य पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्र पशवो मृगेन्द्र वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशास्य दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारेश नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिक्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवैश्च पठेतु सौख्यं भुवभोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीराहुस्तोत्रम् शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगे सस्तीक्ष्णद्रष्टः क्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो निहतः पठेत् जपत्वा तु प्रतिमां रय्यां श्रीसज्जामाससुस्थितां नीलैर्गन्धाक्षतैर्पुष्पैः
भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्या अष्टोत्तरं शतं हुत्वैव भक्तिमान् राहुं प्रार्थयेद्गहनायकम् सर्वापद्वीनि व्यर्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकरालवदन रविश्चन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगराल्लास्य गदाम्ने नाशयात्खिलान् स्वरभानु सर्ववदन सुधाकर विमर्दन सुरासुरवरस्तुत्यं सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान् जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात् श्रीकेतुस्तोत्रम् शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद् गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशे महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्तधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीत केतुः शातस्य सौखदः वत्सरं प्रयतां भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरं शतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत् श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्काशं काशपेयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं शिरोर्धारणवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमां बुधं सौम्यं सोमगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं
हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेषु समाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेदुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वा प्रशमं यान्ति व्यासो ब्रूतेन संशयः कौणान्तको रौद्रयमूथ वभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुरा किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशास्य दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारेश नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिह्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवैश्च पठेतु सौख्यं भुवभोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कौणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीराहुस्तोत्रम् शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगे सस्तीक्ष्णद्रष्टः
क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो निहतः पठेत्। जपत्वा तु प्रतिमां रय्यां श्रीसज्जामासुस्थितां नीलैर्गन्धाक्षतैर्पुष्पैः भक्त्या सम्पूजयत्नतः। विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्या अष्टोत्तरं शतम्। हुत्वैव भक्तिमान् राहुं प्रार्थयेद्गहनायकम्। सर्वापद्वीनि व्यर्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकरालवदन रविश्चन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलातिगराल्लास्य गदां नाशयात्खिलान्। स्वरभानु सर्ववदन सुधाकर विमर्दन सुरासुरवरस्तुत्यं सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान् जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात्। श्रीकेतुस्तोत्रम् शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशे महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्तधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिः संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीत केतुः शातस्य सौखदः वत्सरं प्रयतां भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरं शतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्काशं काशप्रियं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं शिरोर्धारणवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं
रूपेण प्रतिमां बुधं सौम्यं सोमगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेषु समाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेदुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वा प्रशमं यान्ति व्यासो ब्रूतेन संशयः कोणान्तको रौद्रयमोऽथ वभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुरा किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रा पशवो मृगेन्द्र वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशास्य दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारेश नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिक्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवैश्च पठेतु सौख्यं भुवभोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातरुत्थाय पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीराहुस्तोत्रम् शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमं
आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगेशस्तीक्ष्णद्रष्टः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यां यो निहतः पठेत् जपत्वा तु प्रतिमां रय्यां श्रीसज्जामासुस्थितां नीलैर्गन्धाक्षतैर्पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्या अष्टोत्तरं शतं हुत्वैव भक्तिमान् राहुं प्रार्थयेद्गहनायकम् सर्वापद्वीनि व्यर्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकरालवदन रविश्चन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगराल्लास्य गदाम्ने नाशयात्खिलान् स्वरभानु सर्ववदन सुधाकर विमर्दन सुरासुरवरस्तुत्यं सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान् जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टां राज्यमवाप्नुयात्। श्रीकेतुस्तोत्रम् शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशे महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्तधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्ये च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिः संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीत केतुः शातस्य सौखदः वत्सरं प्रयतां भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरं शतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्काशं काशपेयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं शिरोर्धारणवसम्भवं
नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमां बुधं सौम्यं सोमगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेषु समाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेदुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वा प्रशमं यान्ति व्यासो ब्रूते न संशयः।